अथ श्री भवानी भुजंग प्रयात स्तोत्रम्। षडाधार पंकेरुहान्तर्विराजत् सुषुम्नान्तरालेति तेजोल्लसन्तीं सुधामण्डलं द्रावयन्तीं पिबन्तीं सुधामूर्तिमीडे चिदानन्दरूपाम् ज्वलत्कोटिबालार्कभासारुणाङ्गीं सुलावण्यशृङ्गारशोभाभिरामाम् महापद्मकिञ्जल्कमध्ये विराजत् त्रिकोणे निषण्णां भजे श्रीभवानीम् क्वणत्किङ्किणीनूपुरोद्भासि रत्नप्रभालीढलाक्षाद्रपादाब्जयुग्मम् अजेशाच्युताद्यैः सुरैः सेव्यमानं महादेवी मन्मूर्निते भावयामि सुषोणाम्बराबद्धनीविविराजन् महारत्नकाञ्चीकलापं नितम्बम् स्फुरद्दक्षिणावर्तनाभिञ्च तिस्रो वलीरं यतेरोमराजिं भजेऽहम् लसद्वृत्तमुत्तुङ्गमाणिक्यकुम्भोपमश्रीस्तनद्वन्द्वमम्बाम्बुजाक्षी भजे दुग्धपूर्णाभिरामं तवेदं महाहारदीप्तं सदा प्रस्नुतास्यम् शिरीषप्रसूनोल्लसद्बाहुदण्डैर्ज्वलद्बाणकोदण्डपाशाङ्कुशैश्च चलत्कङ्कणोदारकेयूरभूषो ज्वलद्भिर्लसन्तीं भजे श्रीभवानीम् शरत्पूर्णचन्द्रप्रभापूर्णबिम्बाधरस्मेरवक्त्रारविन्दां सुशान्ताम् सुरत्नावलीहारताटङ्कशोभां महासुप्रसन्नां भजे श्रीभवानीम् सुनासापुटं पद्मपत्रायताक्षं यजन्तः श्रियं दानदक्षं कटाक्षम् ललाटोल्लसद्गन्धकस्तूरिभूषोज्ज्वलद्भिः स्फुरन्तीं भजे श्रीभवानीम् चलत्कुन्तलान्तर्भ्रमद्भृङ्गवृन्दां घनस्निग्धधम्मिल्लभूषोज्ज्वलन्तीम् स्फुरन्मौलिमाणिक्यमध्येन्दुरेखा विलासोल्लसद्दिव्यमूर्धानमीडे इति श्रीभवानी स्वरूपं तदेवं प्रपञ्चात् परञ्चातिसूक्ष्मं प्रसन्नम् स्फुरत्वम्बबिम्बस्य मे हृत्सरोजे सदा वाङ्मयं सर्वतेजोमयं च गणेशानिमाद्याखिलैः शक्तिवृन्दै स्फुरत् श्रीमहाचक्रराजोल्लसन्तीम् परां राजराजेश्वरीं त्वां भवानीं शिवाङ्कोपरिस्तां शिवां भावयेऽहम् त्वमर्कस्त्वमग्निस्त्वमिन्दुस्त्वमापस्त्वमाकाशभूर्वायवस्त्वं चिदात्मा त्वदन्यो न कश्चित् प्रकाशोऽस्ति सर्वं सदानन्दसंवित्स्वरूपं तवेदम् गुरुस्त्वं शिवस्त्वं च शक्तिस्त्वमेव त्वमेवासि माता पितासि त्वमेव त्वमेवासि विद्या त्वमेवासि बुद्धिर्गतिर्मे मतिर्देवि सर्वं त्वमेव श्रुतीनामगम्यं सुवेदागमाद्यैर्महिम्नो न जानाति पारं तवेदम् स्तुतिं कर्तुमिच्छामि ते त्वं भवानी क्षमस्वेदमम्ब प्रमुग्धः किलाहम् शरण्ये वरेण्ये सुकारुण्यपूर्णे हिरण्योदराद्यैरगम्येति पुण्ये
भवारण्यभीतं च मां पाहि भद्रे नमस्ते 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 भवानी इमामन्वहं श्रीभवानी भुजङ्गस्तुतिर्यः पठेत् श्रोतुमिच्छेत तस्मै स्वकीयं पदं शाश्वतं चैव सारं श्रियं चाष्टसिद्धिं भवानी ददाति भवानी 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 त्रिवारं मुदारं मुदा सर्वदा ये जपन्ति न शोकं न मोहं न पापं न भीतिः कदाचित् कथञ्चित् कुतश्चित् जनानाम् इति श्रीमच्छङ्कराचार्य विरचित श्रीभवानी भुजङ्ग प्रयात स्तोत्रं सम्पूर्णम्।